ॐ दुर्गायै नमः ॐ शिवायै नमः ॐ महालक्ष्मी नमः ॐ महागौर्यै नमः ॐ चण्डिकायै नमः ॐ सर्वज्ञायै नमः ॐ सर्वलोकेश्यै नमः ॐ सर्वकर्मफलप्रदायै नमः ॐ सर्वतीर्थमयायै नमः ॐ पुण्याय नमः ॐ देवयोनये नमः ॐ अयोनिजायै नमः ॐ भूमिजायै नमः ॐ निर्गुणायै नमः ॐ आधारशक्त्यै नमः ॐ अनीश्वर्ये नमः ॐ निर्गुणायै नमः निरहङ्काराय नमः ॐ सर्वगर्वविमर्दिन्ये नमः ॐ सर्वलोकप्रियायै नमः ॐ वान्यै नमः ॐ सर्वविद्याधिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्रे नमः ॐ वनीष्यै नमः ओम विंध्यवासिन नमः ओम तेजो नमः ओम महामात्रे नमः ओम कोटि सूर्य समप्रभाये नमः ओम देवताये नमः ओम बहिनी रूपाये नमः ओम सतेजसे नमः ओम वर्णरूपिन्ये नमः गुणाश्रयायै नमः ॐ गुणमध्यायै नमः ॐ गुणत्रयविवर्जितायै नमः ॐ कर्मज्ञानप्रदायै नमः ॐ कान्तायै नमः ॐ सर्वसंहारकारिण्यै नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्ष्यै नमः ॐ कामासंहन्त्यै नमः ॐ कामक्रोधविवर्जितायै नमः ॐ शाङ्कर्यै नमः ॐ शाम्भव्यै नमः ॐ शान्तायै नमः ॐ चन्द्रसूर्याग्निलोचनायै नमः ॐ सुजयायै नमः ॐ जयायै नमः ॐ भूमिष्ठाय नमः ॐ जाह्नव्यै नमः ॐ जनपूजितायै नमः ॐ शास्त्रायै नमः ॐ शास्त्रमयायै नमः नित्यायै नमः ॐ शुभायै नमः ॐ चन्द्रार्धमस्तकायै नमः ॐ भारत्यै नमः ॐ भ्रामर्ये नमः ॐ कल्पायै नमः ॐ कराय नमः ॐ कृष्णपिङ्गलाय नमः ॐ ब्राह्ये नमः ॐ यण्ये नमः ॐ रौद्रै नमः ॐ चन्द्रामृतपरिवृतायै नमः ॐ ज्येष्ठायै नमः ॐ इन्दिरायै नमः ॐ महामायायै नमः ॐ जगत्सृष्ट्याधिकारिण्ये नमः ॐ ब्रह्माण्डकोटिसंस्थानायै नमः ॐ कामिन्यै नमः ॐ कमलालयायै नमः ॐ कात्यायन्ये नमः ॐ कलातीतायै नमः ॐ कालसंहारकारिण्यै नमः ॐ योगानिष्ठायै नमः ॐ योगिगम्यायै नमः ॐ योगध्येयाय नमः ॐ तपस्विन्ये नमः ये ओम ज्ञान रूपाये नमः ओम निराकाराये नमः ओम भक्ताभीष्ट फलप्रदाये नमः ओम भूतात्मिकाये नमः ओम भूतमात्रे नमः ओम भूतेश्ये नमः ओम भूतधारिण्ये नमः ओम स्वधानारे मध्यगताये नमः ओम षडाधाराधिवर्धिन्ये नमः ॐ मोहितायै नमः ॐ अंशुभमायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्माय नमः ॐ मात्राय नमः ॐ निरालसाय नमः ॐ निमग्नाय नमः ॐ नीलसङ्कासाय नमः ॐ नित्यानन्दिन्ये नमः ॐ हरये नमः ॐ परायै नमः ॐ सर्वज्ञानप्रदायै नमः ॐ अनन्तायै नमः ॐ सत्यायै नमः ॐ दुर्लभरूपिण्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वगतायै नमः ॐ सर्वाभीष्टप्रदायिन्ये नमः इति श्रीदुर्गाष्टोत्तरशतनामावलिसम्पूर्णम्